श्री गुरुभ्यो नमः। महाभाष्यं पस्पशाह्निकं पूर्वतन कक्ष्यायाम् अयं प्रश्नः कृतः। सिद्धे शब्दार्थसम्बन्धे इत्यत्र शब्दे नित्ये सति अर्थे नित्ये सति तयोः सम्बन्धे अपि नित्ये सति इदं शास्त्रं प्रवृत्तम् इति इतः परम् आगमिष्यति इति उक्तं। तत्र शब्दः नित्यः अर्थः नित्यः तयोः सम्बन्धः अपि नित्यः इति कथं वा ज्ञायते भवता इति प्रश्नः कृतः। वार्तिकद्वितीयखण्ड अवतरणभाष्यं वार्तिकम् एवमस्ति। सिद्धे शब्दार्थसम्बन्धे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति सम्पूर्णं वार्तिकं। तत्र खण्डशः गृहीत्वा व्याख्या क्रियते भाष्यकारैः। प्रथमं सिद्धे शब्दार्थसम्बन्धे इति तत् गृहीत्वा व्याख्यानं कृतं। लोकतः इति द्वितीयखण्डः, तदर्थमेव अवतारिका वार्तिकद्वितीयखण्ड अवतरणभाष्यं। कथं पुनर्ज्ञायते सिद्धशब्दः अर्थः सम्बन्धश्च इति। लोकतः एवञ्च लोकव्यवहारं दृष्ट्वा वयं जानीमः किमिति। शब्दोऽपि नित्यः अर्थोऽपि नित्यः तयोः सम्बन्धोऽपि नित्यः इत्युक्ते व्याकरणशास्त्रेण एव शब्दानाम् उत्पत्तिः क्रियते। शब्दोत्पत्तिः तावत् व्याकरणाधीना इति बहवः चिन्तयन्ति। तथा न, सर्वं यथा पूर्वं लोके विद्यते। सर्वमित्युक्ते एतत् त्रितयमपि तत्सर्वं सिद्धं, तस्य निर्वर्तनं तावत् उत्पादनं मम कार्यं नास्ति। सिद्धे सति मया इदम् अनुशासनम् आरब्धम् इति तदर्थम् इदं। लोकतः यत् लोके अर्थमर्थमुपादाय शब्दान् प्रयुञ्जते। जनाः कथं व्यवहरन्ति इति पृष्टे अर्थमर्थमुपादाय, अर्थं बुद्ध्वा शब्दरचना इति वयं वदामः। कमपि अर्थम् आश्रित्य एव एकैकं शब्दं प्रयुङ्क्ते। इत्युक्ते कम्बुग्रीवादिमत् विशिष्टपदार्थं मनसि निधाय तादृशपदार्थं बोधयितुमेव घटः इति शब्दः प्रयुज्यते। मम मनसि तादृशपदार्थः एव नास्ति, केवलं तत्र व्यर्थमहं घटः इति उक्तवान् इति प्रायः कोऽपि न वदति किल। तथा अतः अर्थमर्थमुपादाय इत्युक्ते यं कमपि अर्थम् आदाय एव तद्वाचकशब्दान् वदति लोकः। तेन किं ज्ञायते, व्याकरणप्रणयनात् पूर्वमेव अर्थोऽपि विद्यते शब्दोऽपि विद्यते, तस्य अर्थस्य तस्य शब्दस्य च मध्ये सम्बन्धोऽपि पूर्वमेव विद्यते इति ज्ञायते। यल्लोके अर्थमर्थमुपादाय शब्दान् प्रयुञ्जते नैषां निर्वृत्तौ यत्रं कुर्वन्ति। इदानीं न येषाम् इत्युक्ते येषां शब्दानाम्। इदानीं मम पुरतः एकः पदार्थः अस्ति। प्रथमं तावत् कम्बुग्रीवादिमन्तं पदार्थं दृष्ट्वा पिता घटः इति उक्तवान्। तदनन्तरं पुत्रः आगच्छति, कम्बुग्रीवादिमन्तं पदार्थं बोधयितुं मम एकः शब्दः अपेक्ष्यते, अतः नूतनतया एकं शब्दम् उत्पादयामि इति तादृश उत्पादने प्रयत्नं न कुरुते पुत्रः। सः किं करोति, तम् अर्थं बोधयितुं पिता वा भवतु प्रयोजकवृद्धः वा भवतु, सामान्यतया पिता इति उक्तवान्, तत्र पित्रा यः शब्दः प्रयुक्तः तमेव शब्दम् आदाय अयमपि घटः इत्येव वदति। नूतनशब्दानाम् उत्पादने प्रयत्नं न करोति। न येषां निर्वृत्तौ, निर्वृत्तिः नाम तत्र उत्पत्तिः, न येषां निर्वृत्तौ यत्रं कुर्वन्ति। एतेन किं ज्ञायते, अर्थः अपि नित्यः शब्दोऽपि नित्यः सम्बन्धोऽपि नित्यः, विशिष्य शब्दः नित्यः। इत्युक्ते व्याकरणशास्त्रेण येषां शब्दानां लक्षणं क्रियते, अनुशासनं क्रियते, ते शब्दाः नित्याः एव। अयं वदति
यदा तावत् नूतनं किञ्चित् वयं कुर्मः तदानीं तत्सर्वम् अनित्यम् इति जानीमः। यदि नूतनतया किमपि न क्रियते, पूर्वं विद्यमानमेव प्रयुज्यते, स्वीक्रियते, तेन किं ज्ञायते? तत् नित्यम् इति ज्ञायते। तद्वदन्ति ये पुनः कार्याः भावाः इत्युक्ते ये पदार्थाः, भावाः नाम पदार्थाः, कार्याः नाम अनित्याः, ये पदार्थाः अनित्याः सन्ति तेषां निर्वृत्तौ यत्नः क्रियते, यत्नं कुर्वन्ति। एवञ्च येषां पदार्थानां निर्वृत्त्यर्थम् उत्पत्त्यर्थं वयं प्रयत्नं कुर्मः, ते पदार्थाः अनित्याः इत्युक्ते किमर्थं तेषां पदार्थानाम् उत्पत्त्यर्थं वयं प्रयत्नं कुर्मः इति पृष्टे ते पदार्थाः न सन्ति इति कृत्वा एव। यदि ते पदार्थाः पूर्वमेव भवेयुः तर्हि उत्पत्त्यर्थं प्रयत्नं वयं न कुर्मः किल। एवञ्च येषाम् उत्पत्त्यर्थं प्रयत्नं वयं कुर्मः ते पदार्थाः अनित्याः। येषां पदार्थानाम् उत्पत्त्यर्थं प्रयत्नं न कुर्मः वयं, परन्तु विद्यमानानेव पदार्थान् आदाय व्यवहरामः, ते पदार्थाः अनित्याः इति जानीमः। ये पुनः कार्याः भावाः निर्वृत्तौ तावत् तेषां यत्नः क्रियते तद्वदति। तद्यथा घटेन कार्यं करिष्यन्, अत्र विशेषेण शब्दविषये एव शब्दः तावत् व्याकरणशास्त्रेणैव उत्पाद्यः इति न इति तम् अंशं तावत् मुख्यतया स्वीकृत्य अयं विचारः प्रवर्तते। तद्यथा घटेन कार्यं करिष्यन्, मम निकटे घटः नास्ति, परन्तु घटेन जलानयनं मम अपेक्ष्यते, तदानीं किं करोमि? घटेन कार्यं करिष्यन् अहं किं करोमि? कुम्भकारकुलं गत्वा कुम्भकारः तस्य कुलम् इत्युक्ते तस्य गृहं गत्वा अहं किं वदामि? कुरु घटम्, एकं घटं कुरु, कार्यमनेन करिष्यामि, अनेन घटेन जलम् आनेष्यामि इति अहं वदिष्यामि। तेन किं ज्ञायते? घटः नास्ति इति ज्ञायते। कुरु घटं कार्यमनेन करिष्यामि इति न तद्वत् शब्दान् प्रयुयुक्षमानः। तद्वत् अहमेव इत्युक्ते कश्चन जनः किं न करोति? शब्दं प्रयोक्तुम् इच्छति, तत्र प्रयुयुक्षमानः शब्दं प्रयोक्तुम् इच्छति। प्रयुयुक्षमानः वैयाकरणस्य गृहं गत्वा अहं तावत् शब्दान् प्रयोक्तुम् इच्छामि, अतः शब्दानाम् उत्पत्तिं कुरु इति कदापि न वदति। परन्तु किं करोति? पिता कीदृशशब्दं प्रयुङ्क्ते इति पश्यति, तमेव शब्दमादाय स्वयमपि प्रयुङ्क्ते। एतेन किं ज्ञायते? शब्दाः नित्याः एव। नित्येषु शब्देषु सत्सु केवलम् अनुशासनमेव, तेषां शब्दान् अनुसृत्य शासनमेव क्रियते अस्माकं शास्त्रेण इति। तद्यथा घटेन कार्यं करिष्यन् कुम्भकारकुलं गत्वा कुरु घटं कार्यमनेन करिष्यामि इति न तद्वत् शब्दान् प्रयुयुक्षमानः वैयाकरणकुलं गत्वा कुरु शब्दान् प्रयोक्ष्ये इति न तावती एव अर्थमुपादाय शब्दान् प्रयुञ्जते। एवञ्च यथा विद्यते तथैव अर्थम् इत्युक्ते घटशब्दः कम्बुग्रीवादिमति अर्थे विद्यते वा, तर्हि तथा एव कम्बुग्रीवादिमन्तम् अर्थम् आदाय घटः इति शब्दं तावत् प्रयुङ्क्ते। तावती एव अर्थमुपादाय शब्दान् प्रयुञ्जते। एवञ्च शब्दः नित्यः इति कथं ज्ञायते? लोकतः ज्ञायते। तदनन्तरं यदि शब्दः नित्यः, अर्थः नित्यः, सम्बन्धः अपि नित्यः, तत्सर्वं लोकव्यवहारेण यदि ज्ञायते तर्हि व्याकरणशास्त्रेण किं वा क्रियते इति पृच्छति। यदि तर्हि लोकः येषु प्रमाणं, येषु इत्युक्ते शब्दनित्यत्वे, अर्थनित्यत्वे, सम्बन्धनित्यत्वे च लोकः प्रमाणं, किं शास्त्रेण क्रियते इति पृच्छति। वार्तिकतृतीयखण्ड अवतरणभाष्यं धर्मनियमाधिकरणम् इति अस्य नाम। इत्युक्ते धर्मनियमः,
लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति। अर्थप्रयुक्ते इदानीं पुनः अपि लोकतः इति शब्दः अत्र उच्यते। अर्थप्रयुक्ते शब्दप्रयोगे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे अत्र शब्दप्रयोगः कथमस्ति इत्युक्ते अर्थप्रयुक्तः अस्ति। अर्थेन प्रयुक्तः नाम किम् इत्युक्ते कम्बुग्रीवादिमान् पदार्थः एव घटः इति शब्दं प्रयोक्तुं प्रयोजयति इत्युक्ते कम्बुग्रीवादिमन्तं पदार्थं मनसि निधाय एव अहं घटः इति शब्दं वदामि। एवञ्च घटः इति शब्दप्रयोगे प्रयोजकः कः इत्युक्ते सः पदार्थः एव। एवञ्च मम प्रयोगः कीदृशः इति पृष्टे अर्थप्रयुक्तः मम शब्दप्रयोगः। अर्थेन प्रयुक्तः सन्नेव कथं वा अर्थेन किम् अर्थः प्रयोजयति वा आम् तत्र मनसि अर्थं बुद्ध्वा शब्दरचना इति इतः पूर्वम् उक्तवान्। मनसि कम्बुग्रीवादिमान् मनसि वा भवतु बुद्धौ वा कम्बुग्रीवादिमान् पदार्थः अस्ति। एवञ्च तादृशपदार्थं बोधयितुम् इच्छा विद्यते। अतः मम तत्र या इच्छा विद्यते तत्र विषयीभूतः सः पदार्थः स एव पदार्थः तत्र घटः इति शब्दं प्रयोक्तुं मां प्रेरयति। एवञ्च अयं शब्दप्रयोगः घट इति शब्दप्रयोगः कथमस्ति इति पृष्टे अर्थप्रयुक्ते अर्थेन प्रयुक्तः अस्ति अयं शब्दप्रयोगः। लोकतः अर्थप्रयुक्ते शब्दप्रयोगे एवञ्च शब्दप्रयोगः अपि लोके सिद्धः। लोकतः सर्वं सिद्धम् इत्युक्ते शब्दोऽपि नित्यः अर्थोऽपि नित्यः सम्बन्धोऽपि नित्यः इति लोकतः ज्ञायते। एवञ्च अर्थप्रयुक्तः शब्दप्रयोगः अपि सिद्धः एव विद्यते। तर्हि शास्त्रेण किं क्रियते? शास्त्रेण धर्मनियमः इति। शास्त्रेण धर्मनियमः क्रियते। नियमः क्रियते। नियमः नाम कः इति पृष्टे सिद्धे सत्यारम्भः नियमाय भवति इति वयं वदामः। तत्र लोकप्रयोगे साधुशब्दाः अपि सन्ति असाधुशब्दाः अपि सन्ति। तत्र शिष्टाः साधुशब्दान् एव प्रयुञ्जते शिष्टाः, अशिष्टाः असाधुशब्दान् एव प्रयुञ्जते। अयं शिशुः उभयविधप्रयोगमपि पश्यति। सिद्धे शब्दे इत्युक्ते साधुशब्दोऽपि सिद्धः असाधुशब्दोऽपि सिद्धः। तत्र शिष्टविषये गौः इति शब्दः श्रूयते अनेन शिशुना। अशिष्टविषये तावत् गावी इति शब्दः श्रूयते अनेन शिशुना। तर्हि सिद्धः शब्दः साधुशब्दः अपि सिद्धः असाधुशब्दः अपि सिद्धः। अर्थः उभयत्र कम्बुग्रीवादिमानेव पदार्थः वाच्यः तदपि सिद्धं। सम्बन्धः तादृशकम्बुग्रीवादिमत्पदार्थेन साकं गौः इति पदस्यापि सम्बन्धः विद्यते। तेनैव कम्बुग्रीवादिमता पदार्थेन गावी इति शब्दस्यापि सम्बन्धः विद्यते। व्याकरणशास्त्रे साधुशब्दः अपि शक्तः असाधुशब्दः अपि शक्तः एव। असाधुशब्दे भ्रमः इति नास्ति सिद्धान्तः, तत्रापि शक्तिः अस्ति इत्येव वैयाकरणाः वदन्ति। तर्हि एतदुभयं सिद्धं। तर्हि सिद्धे शब्दार्थसम्बन्धे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे इत्यत्र अयं शिशुः शिष्टप्रयोगानुरोधेन तन्मास्तु पशुपदार्थं बोधयितुं गौः इत्यपि प्रयोक्तुं शक्नोति अयं शिशुः युत्पित्सुः। गावी इत्यपि प्रयोक्तुं शक्नोति। एवञ्च एतदुभयं सिद्धं। सिद्धे सति शास्त्रं व्याकरणशास्त्रं किं कुरुते इति पृष्टे गौः इत्यादि शिष्टप्रयुक्तानां शब्दानाम् एव विषये प्रकृतिप्रत्ययविभागादिकं प्रदर्शयति व्याकरणशास्त्रं। गावी गोणी इत्यादि शब्दानां प्रकृतिप्रत्ययविवरणं न कुरुते व्याकरणशास्त्रं। तर्हि शास्त्रेण किम् एतेषां शिष्टप्रयुक्तानां केषांचित् शब्दानामेव अनुशासनं करोति, अन्येषाम् अनुशासनं न करोति
इति ज्ञाते अयं शिशुः किं जानाति एते शब्दाः प्रयोक्तव्याः इति शास्त्रं मां प्रेरयति इति शिशुः जानाति। ये के शिष्टप्रयुक्ताः शब्दाः प्रयोक्तव्याः। तर्हि तत्र संशयः भवति, यदा तावत् शब्दद्वयमपि प्रयोक्तुम् अहं शक्नोमि, साधुशब्दानपि प्रयोक्तुं शक्नोमि, असाधुशब्दानपि प्रयोक्तुं शक्नोमि अहं, तर्हि साधुशब्दाः प्रयोक्तव्याः इति किमर्थं वदति शास्त्रं? मया पूर्वमेव प्रयुज्यन्ते एव किल, तर्हि पुनः तद्विषये किमर्थम् अनुशासनं क्रियते इति विचार्यमाणे नियमाय भवति सिद्धे सत्यार। तर्हि एते एव शब्दाः प्रयोक्तव्याः, एतद् भिन्नशब्दाः न प्रयोक्तव्याः इति नियमः सिद्ध्यति। अतः शास्त्रेण किं सिद्ध्यति इत्युक्ते नियमः सिद्ध्यति। प्रश्नः किमर्थं शास्त्रम् इति, तस्य उत्तरं नियमः इति। नियमः किमर्थं क्रियते इति प्रश्नः। तत्र किमर्थम् इति पृष्टे एतादृशनियमेन, कः नियमः? साधुशब्दविषये एव अनुशासनं प्रवर्तते इति कृत्वा, अथवा शब्दानुशासनस्य विषयत्वेन साधुशब्दाः एव सन्ति इति कृत्वा किं ज्ञायते? साधुशब्दाः एव प्रयोक्तव्याः इति ज्ञायते। साधुशब्दाः प्रयोक्तव्याः इति ज्ञायते। साधुशब्दाः पूर्वमेव मया प्रयोगविषयीभूताः एव किल इति पृष्टे साधुशब्दाः एव प्रयोक्तव्याः, अन्ये तावत् न प्रयोक्तव्याः इति अन्येषां निवृत्तिः भवति। तत् जानाति अयं शिशुः। नियमस्य किं फलम् इति पृष्टे धर्मनियमः इत्युक्ते तथा धर्मः अस्ति। कः धर्मः? साधुशब्दः एव प्रयोक्तव्यः इति शास्त्रं विद्यते। अतः तेन शास्त्रेण कः भवति? नियमः भवति। तत्र धर्मार्थः नियमः धर्मनियमः, धर्मप्रयोजनः धर्माय नियमः धर्मनियमः, धर्मार्थः वा नियमः धर्मनियमः, धर्मप्रयोजनः वा नियमः धर्मनियमः। तर्हि तत्र धर्मप्रयोजनः लिङ्गादिविषयेन नियोगाख्येन धर्मेण प्रयुक्तः। तत्र धर्मप्रयोजनः इति तृतीयं स्वीकरोमि। प्रथममहं धर्मप्रयोजनः नियमः इत्युक्ते धर्मः अस्ति। धर्मः नाम तत्र शास्त्रमस्ति। किं शास्त्रम्? अपशब्दाः न प्रयोक्तव्याः, साधुशब्दाः एव प्रयोक्तव्याः इति नियमः अस्ति। एवं च तादृशवाक्यसिद्धः नियमः। किमर्थं शास्त्रम् इत्युक्ते नियमार्थं। नियमः कीदृशः इत्युक्ते धर्मप्रयोजनः नियमः इत्युक्ते धर्मेण धर्मबोधकवाक्येन प्रयुक्तः अस्ति, बोधितः अस्ति सः नियमः। तादृशनियमपरिपालनं कर्तुमेव व्याकरणशास्त्रमस्ति इति धर्मप्रयोजनः नियमः धर्मनियमः। लिङ्गादिविषयेन नियोगाख्येन धर्मेण प्रयुक्तः इत्यर्थः। तदनन्तरं धर्मार्थः वा नियमः धर्मनियमः, तत् द्वितीयमहं स्वीकरोमि। धर्मार्थः नियमः इत्युक्ते अयं नियमः विद्यते किल, नियमः एव स्वतः धर्मः भवति। धर्मार्थः नियमः इति तत्र धर्माय नियमः इति प्रथमं तत् स्वीकरोमि। धर्माय नियमः इति यूपाय दारु इतिवत् तत्र दारु एव स्वतः यूपः भवति, तद्वत् अयं नियमः एव धर्मः भवति। एवञ्च केनचित् वाक्येन प्रयुक्तः एव अयं नियमः इति प्रथमपक्षः। तदानीं धर्मप्रयोजनः नियमः इति। अयं नियमः एव स्वतः धर्मरूपः अस्ति। यथा वा दारु एव तदनन्तरं कालान्तरे तत्र यूपत्वेन परिणमते, तद्वत् अयं नियमः एव धर्मः भवति। कः नियमः? असाधुशब्दः यदि न प्रयुज्यते, साधुशब्दः यदि प्रयुज्यते, तर्हि साधुशब्दप्रयोगः एव धर्मः भवति इति धर्माय नियमः धर्मनियमः। तदनन्तरं धर्मार्थः वा नियमः इत्युक्ते साधुशब्दप्रयोग अनन्तरं धर्मः भवति। साधुशब्दप्रयोग अनन्तरं धर्मः भवति। अतः
धर्मार्थः नियमः इत्युक्ते अस्य नियमस्य अर्थः फलं किम् इति पृष्टे धर्मः। एवञ्च पुनः एकवारं वदामि, शास्त्रेण किं क्रियते इति प्रश्नः, नियमः क्रियते इति उत्तरं। नियमः किमर्थः इति, किमर्थं नियमः क्रियते इति प्रश्नः, तदानीं त्रिविध उत्तराणि। एवं नियमः कर्तव्यः इति वाक्यं विद्यते, नापभाषित वै ब्राह्मणं म्लेच्छोः वा एष यदपशब्दः न म्लेच्छित वै नापभाषित वै इति पूर्वम् अस्माभिः दृष्टं। तत्र सर्वत्र एवं एतादृश धर्मबोधकवाक्यानि सन्ति। एतादृश धर्मवाक्येन नियमः बोधितः, अतः धर्मप्रयोजनः नियमः, धर्मनियमः। धर्मनियमः इति समासः, तत्र धर्मप्रयोजनः नियमः धर्मनियमः इति एवं रीत्या विग्रहः तस्मिन् पक्षे। एवं वाक्यमस्ति इति कारणात्, वाक्यं कीदृशम्, अपशब्दानां प्रयोगः न कर्तव्यः, साधुशब्दानामेव प्रयोगः कर्तव्यः, साधुशब्दप्रयोगेण पुण्यं भवति इत्येवं रीत्या धर्मः इत्युक्ते धर्मबोधकवाक्यं विद्यते इति कारणात्, तेन वाक्येन नियमः बोधितः इति कारणात् तादृशनियमार्थमेव इदं शास्त्रं प्रवृत्तम् इति तथा उत्तरं प्रथमं धर्मनियमः। तदनन्तरं तावत् द्वितीयः धर्माय नियमः इति विद्यते किल, अयं नियमः एव धर्मः भवति, एवं नियमः एव स्वतः धर्मस्वरूपः भवति इति तथा धर्माय नियमः इति उक्तं। तृतीयं तावत् धर्मार्थः नियमः। धर्मार्थः नियमः इत्युक्ते अस्य नियमस्य फलं धर्मः। धर्मः अर्थः यस्य सः धर्मार्थः, यस्य नियमस्य अर्थः फलं धर्मः भवति इत्युक्ते अनेन नियमेन धर्मः भवति। एवं रीत्या धर्मः भवति इति कारणादेव मया किम् उक्तम्, एतत् अनेन शास्त्रेण अनुशासनं कृतम् इति उत्तरम्। लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः क्रियते। किमिदं धर्मनियमः इति, धर्माय नियमः धर्मनियमः, धर्मार्थः वा नियमः धर्मनियमः, धर्मप्रयोजनः वा नियमः धर्मनियमः इत्येवं रीत्या उत्तरं दत्तं। तदनन्तरं यथा लौकिकवैदिकेषु सर्वत्र यत्र यत्र नियमः क्रियते तत्र सर्वत्र सः नियमः कथं भवति इत्युक्ते धर्मार्थः नियमः भवेत् अथवा धर्मप्रयोजनः नियमः भवेत् अथवा तत्र धर्माय नियमः भवेत् इति तदर्थम् उदाहरति। यथा लौकिकवैदिकेषु इति, तत्र लौकिकवैदिकेषु इत्यस्य यथा लोके वेदे च इति तात्पर्यं। लोके अपि यत्र यत्र नियमः तत्र सर्वत्र एवमेव, वेदे अपि यत्र यत्र नियमः तत्र सर्वत्र एतादृश व्यवहारः एव भवति इति तत् वदति। यथा लौकिकवैदिकेषु, अत्र वस्तुतः यथा लोके वेदे च इत्यपि वक्तुं शक्नोति वृत्तिकारः, वार्तिककारः, परन्तु लौकिकवैदिकेषु इति प्रयुक्तवान्। किमर्थमेवं सः उक्तवान्, किमर्थं प्रयुक्ते वार्तिककारः इति तद्विषये किञ्चित् पृच्छति भाष्यकारः। प्रियतद्धिताः दाक्षिणात्याः, दाक्षिणात्यानां तावत् तद्धितप्रयोगे अतीव इच्छा विद्यते इति वदन्ति भाष्यकाराः। एतेन किं ज्ञायते, वार्तिककाराः इत्युक्ते कात्यायनमहर्षयः ते दाक्षिणात्याः, भारतदेशस्य दक्षिणप्रदेशे एव ते आसन् इति कथं ज्ञायते, भाष्ये एतादृशभाष्यव्यवहारात् ज्ञायते। तर्हि महर्षयः, कात्यायनमहर्षयः यथा लोके वेदे इत्यपि वक्तुं शक्नुवन्ति, तत् त्यक्त्वा यथा लौकिके वैदिके इति उक्तवन्तः। किं कारणम् इत्युक्ते ते दाक्षिणात्याः, दाक्षिणात्यानां तद्धितप्रयोगे अत्यन्तं रुचिः इति। प्रियतद्धिताः दाक्षिणात्याः यथा लोके वेदे च इति प्रयोक्तव्ये यथा लौकिकवैदिकेषु इति प्रयुञ्जते इति प्रथमं किञ्चित् अवहेलनमेव कृतवन्तः। तदनन्तरं वदन्ति न न, यथा वेदे लोके इति मास्तु, लौकिके वैदिके इत्युक्ते लौकिकसिद्धान्ते वैदिकसिद्धान्ते
इति सिद्धान्तपरतया अयं शब्दः प्रयुज्यते। अतः साधुरेव अयं प्रयोगः। अथवा युक्त एव तद्धितार्थः, यथा लौकिकवैदिकेषु च कृतान्तेषु, कृतान्तः नाम सिद्धान्तः इति। लोके तावत् इति लौकिकसिद्धान्ते नियमः कथम् अस्ति, वैदिकसिद्धान्ते कृतान्ते नियमः कथम् अस्ति इति इतः परं प्रतिपादयिष्यन्ति। एतावता समापयामः। श्रीगुरुभ्यो नमः।